बृहस्पतये नमः। उद्धोदुण्डरे गणपतये नमः। सरस्वत्यै नमः। महालक्ष्मी नमः। द्वारे सूत्रकुण्डे विद्याकलासनाय नमः। विद्याकलामूर्तये नमः। रक्तवर्णां कवर्धेषु त्रिवक्त्राचतुर्भुजः सत्याभयाक्षमालाच्च विद्याध्वरसंहिताम्। ॐ ह्रीं विद्याधराय नमः। द्वारे पूर्वकुण्डे गङ्गाधराय नमः। गङ्गामूर्तये नमः। गङ्गाय नमः। द्वारे पश्चिमकुण्डे गौर्यासनाय नमः। गौरीमूर्तये नमः। गौर्यै नमः। द्वारे पूर्वशाखायां सिद्धवे नमः। द्वारे पश्चिमशाखायां सरस्वत्यै नमः। अथोदुम्बरे ॐ ह्रीं अस्त्राय द्वारपालकाय नमः। ॐ ह्रीं समर्थाय नमः। ॐ ह्रीं समर्थाय नमः। अधिदेवतात्मने ॐ ह्रीं रुद्राय कारणेश्वराय नमः। अधिष्ठातृवेण ॐ ह्रीं अघोरहृदयाय नमः। दारोद्भुजे ॐ ह्रीं सुन्दरीघाय नमः। अग्निगोणध्वजे ॐ ह्रीं वामनाय नमः। इति सम्पूज्यार्घ्यं दत्त्वा आचार्यः पश्चिमद्वारपत्रेण सम्प्रोक्ष्य तोरणमध्ये बलधोरणासनाय नमः। बलधोरणेश्वरे नमः। सत्यायज्ञं भूतयज्ञं च नागयज्ञागदेहिनं भगवान् ध्यायामि बलधोरणं। बलधोरणाय नमः। बलधोरणाधिपतये भद्राय नमः। धातयोः।